युगादिदेव आदिनाथ भगवान का जय हो। श्री मातुंगाचार्य की जय हो। श्री भक्तांबर काव्य की जय हो। अरिहन्ते शरणं गच्छामि, सिद्धे शरणं गच्छामि, धम्मं शरणं गच्छामि। हे प्रभु, आपके आशीर्वाद से मुझे अनंत बल, अनंत शक्ति, अनंत ऊर्जा की प्राप्ति था हो। मैं मेरे जीवन में श्रद्धावान, धनवान, क्रियावान और भक्तिवान बनूं, ऐसा आशीर्वाद प्रदान करो। मेरे सभी शुभ संकल्प आपके आशीर्वाद से पूर्ण हो। मन, वचन, काया से पाप मुक्त बनूं, संसार के सारे सुखों का अनुभव करूं। मेरे जीवन में खूब सफलता, प्रसन्नता मिल रही है। हे प्रभु, आपकी अनंत कृपा, अनंत ऊर्जा मुझ पर बरसाइए। आंख बंद करके अपने संकल्प को 3 बार बोलिए। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान्, कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या, कल्पान्तकालपवनोद्धतनक्रचक्रम्, वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णाणम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान्, कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या, कल्पान्तकालपवनोद्धतनक्रचक्रम्, वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णाणम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान्, कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या, कल्पान्तकालपवनोद्धतनक्रचक्रम्, वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णाणम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा।
वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्त्यकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो
सव्वो हि जीर्णाणम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णाणम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णाणम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णाणम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णाणम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम्
नक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान्
समुद्रसशङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रसशङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रसशङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रसशङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रसशङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ
ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णानम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णानम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णानम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णानम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को
वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं
वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं
अर्हं नमो सव्वो हि जीर्णानम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या
कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णाणम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णाणम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णाणम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णाणम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णाणम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा।
वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्त्यकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो
सव्वो हि जीर्णानम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम्
नक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्त्यकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान्
समुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्त्यकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ
ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को
वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णाणम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्त्यकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णाणम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णाणम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णाणम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णाणम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान्
समुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्त्यकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णानम्
ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं
तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान्
क्षमा सुरगुरु प्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरु प्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरु प्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरु प्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरु प्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं
क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को
वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वोहि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं
वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णानम् ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम् ॐ ह्रीं
अर्हं नमो सव्वो हि जीर्णाणम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरु प्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णाणम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमा सुरगुरु प्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्धतनक्रचक्रम् को वातरीतुमलमम्बुनिधिं भुजाभ्याम्। ॐ ह्रीं अर्हं नमो सव्वो हि जीर्णाणम्। ॐ ह्रीं श्रीं क्लीं जलदेवताभ्यो नमः स्वाहा। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष